यानि कानि च पापानि जन्मान्तरेऽधिकानि च तानि तानि प्रणशन्ते प्रदक्षिणं पदे पदे ॐ हेमसूत महाबाहु तुलसीं तमोस्तकम् हेमसूत महाबाहु तुलसीं तमोस्तकम् पुनर्ददामि सन्तज्य एवं यथेष्टितम् ॐ नमस्ते बहुरूपाय विष्णुवे परमात्मने स्वाहा ॐ अच्युतम् अनन्तगोविन्दं नाम उच्चारणभेषजं दुष्यन्ति सकलरोगाणं तस्य वदाम्यहम् ॐ यानि कानि च पापानि जन्मान्तरेऽधिकानि च तानि प्रणशन्ते प्रदक्षिणं पदे पदे हेमसूत महाबाहु